श्रीमाध्वसिद्धान्तः स्नेहसिद्धान्तः तथा ऐहिकपारत्रिकमानवकल्याणवर्धकः सिद्धान्तः श्रीमत्परमहंसपरिव्राजकाचार्याणां विद्यासम्पदः सम्पादितप्रभुत्वानाम् अत एव अन्वर्थीकृतनामधेयानाम् अत एव प्रचितयशसां श्रीव्यासरायमठाधीशानाम् अष्टोत्तरसहस्र श्री विद्याश्रीपादानां चरणकमलयोः सप्रश्रयं प्रणमति विद्याभिमानी विद्यामठशिष्यः पंचमुखीत्युपावहः वादिराजाचार्यः। आध्यात्मिके जगति तथा लौकिकप्रपञ्चे साधित अनेक विशिष्टकार्याणां श्रीचरणानां सफलजीवने दशाष्टकं वयः श्रीहरिगुरुसेवाभावनया व्यतीतम् इत्ययं विषयः समस्तवैदिकलौकिकजनतासमूहस्य विशिष्टप्रमोदावहः इति निश्चप्रचम्। अस्मिन् शुभावसरे श्रीविद्याश्रीचरणानाम् अभिवन्दनाकार्यक्रमः सार्थकतया तत्त्वविद्यावितरणरूपेण पूर्णविद्याभिमानिभिः तदितरविद्याचिन्तकैश्च सवैभवं विभावितः विद्यते इत्ययम् अभिनन्दनाढ्यो वदन्तः। धन्यम् आत्मानं मन्ये यन्मे श्रीचरणानाम् अभिवन्दनम् अधिकृत्य प्राकट्यमाने ग्रन्थे शोधलेखम् एकं प्रकाशयितुम् अवकाशः लब्धः इति। अहं श्रीमध्वसिद्धान्तः स्नेहसिद्धान्तः तथा ऐहिकपारत्रिकमानवकल्याणवर्धकसिद्धान्तः इति विषयम् अधिकृत्य कांश्चन मद्विचारान् प्रस्तोतुम् उद्युक्तोऽस्मि। तथा च अन्ते श्रीचरणानां सम्बद्ध विशिष्टविषयान् पुरतः स्थापयितुम् उत्सहे प्रायशः सामान्यजनाः विद्वांसश्च श्रीमन्मध्वसिद्धान्तं भेदसिद्धान्तः इत्येव विवर्ण्य तदितर अद्वैतसिद्धान्तादिमतान् खण्डयितुम् एव उद्युक्ताः दृश्यन्ते। अनेन मध्वाचार्यैः प्रतिपादितानां मानवकल्याणोपयोगिमौलिकविचाराणां तत्त्वानां च स्पष्टतया प्रकटीकरणमेव न भवति इति अनुभवसिद्धम्। परमतखण्डनपूर्वकम् एव स्वमतस्थापनम् इति शास्त्रसिद्धः क्रमः इति नियमे अङ्गीकृतेऽपि अस्माकं वादः केवलं परमतखण्डने एव पर्यवसितः मा भूयात् इत्येव तत्त्वकाराणाम् अभिप्रायः इत्यवगन्तव्यम्। तत्रापि आचार्यैः प्रतिपादिते सिद्धान्ते ये मानवस्य नित्यजीवनोपयोगिनियमाः प्रमेयाश्च वर्तन्ते तेषां सावधारणप्रतिपादने उपेक्षा मा भूत् इति सावधारण उद्घोषः आवश्यकः। माध्वप्रमेयाः परस्परं भेदप्रतिपादनेन समाजे सामरस्यं नैव प्रचोदयन्ति इत्येव विरोधिमतानाम् अभिप्रायः भूत्वा तस्यैव प्रचारः भूत्वा माध्वमतम् अधिकृत्य अनादरः एव प्रचारितो भवति इति भयम् आधुनिकविमर्शकानां मनस्सु आविद्धं वर्तते। तथैव भविष्यत् वर्तते इत्येव मनोविप्लवः तान् बाधते। एतत् सर्वं सत्यात् दूरीभूतो विषयः इत्यवगन्तव्यम्। अत एव अस्माभिः माध्वमतस्य प्रतिपादनशैल्यां परिवर्तनम् आवश्यकम् इति प्रतिपादनमेव अस्माकम् अस्य लेखनस्य वादः वर्तते। अस्य नूतनप्रतिपादनशैलेः रूपरेषा अत्र उपस्थाप्यते इति शम्। यदा वायुदेवः श्रीमध्वाचार्यरूपेण जगति अवतीर्णः अभूत् तदानीन्तनकाले मुस्लिं धर्मश्च क्रिश्चन धर्मश्च अद्वैत बौद्धजैनादिमतानां च प्रभावः
शुद्धवैदिकसनातनधर्मस्य उपरि अधिकतया आसीदिति विदितचरमेव भारतीयतत्त्वविचारचिन्तकेभ्यः। तादृशविक्षिप्तकाले जनतासामान्यस्य मनस्सु विक्षोभः स्वाभाविकतया उच्चतमकोटिम् अधिगतः अभूत्। सुखशान्तियोग्यः सामान्यजनः आध्यात्मिकश्रद्धाप्रवृत्तेः विमुखो भूत्वा स्वस्वकर्तव्यकरणस्वभावाच्च दूरीभूतः सन् परस्परं स्नेहप्रवृत्तेः वञ्चितो भूत्वा द्वेष असूयादि शान्तिविघटकमनोभावैः परिप्लुतः सन् चित्तशान्त्या प्रक्षुब्धः एव आसीत्। तदानीन्तनकाले जीवनशैल्यां जीवनपद्धत्यां परिवर्तनम् आवश्यकम् इति निमित्तेन मानवकल्याणाय श्रीमध्वाचार्याः अवतीर्णाः। तादृशविचारान् सनातनधर्मम् अनुसृत्य प्रस्तोतुम् एव तेषाम् आदिमकर्तव्यम् आसीत्। एते प्रप्रथमं तावत् स्नेहम् अधिकृत्य आत्मनः विचारान् पुरस्थापितवन्तः। प्रथमं तावत् जीवेश्वरस्नेहः अवश्यं भवितव्यः मनश्शान्तेः प्राप्त्यर्थं मानवकल्याण अभिवृद्ध्यर्थं च इति ते प्रत्यपादयन्। जीवस्य ईश्वरं प्रति अत्युच्चतमकोटिकस्नेहः आवश्यकः इति तेषां प्रथमः वादः। भेदः स्नेहः भेदसापेक्षः इति जीवेश्वरभेदस्य आवश्यकता आसीत्। अतः भेदं ते स्नेहद्वारा स्थापितवन्तः प्रतिपादितवन्तः इति अवगन्तव्यम्। तथा च तेषां भक्तिविचारम् अधिकृत्य कृता व्याख्या स्पष्टं करोति यत् भक्तिः नाम उच्चतमकोटिकस्नेहः। महात्म्यज्ञानपूर्वस्तु सुदृढः सर्वतोऽधिकः स्नेहो भक्तिरिति प्रोक्तः तया मुक्तिर्न चान्यथा इति ते प्रत्यपादयन्। तथैव जीवः परमेश्वरे अत्युच्चकोटिकं स्नेहं कुर्यात् इति कथयित्वा मानवसमाजस्य नित्यव्यवहाराय एकां रूपरेषां ते प्रत्यपादयन्। अन्यच्च जीवभेदः इत्यत्र मुख्यतत्त्वं जीवस्नेहः इति। जीवः परस्पर अन्यजीवे स्निह्यात्। स्नेहरूपव्यवहारेण द्वेष असूयादि दुर्नीतयः कामक्रोधादि अरिषड्वर्गाः दूरीकृताः भवन्ति इति स्पष्टमेव। अतः मानवे शान्ति समाधान तृप्ति हर्ष सामरस्य अभिवृद्ध्यर्थं परस्परस्नेहः आवश्यकः इति तेषां प्रतिपादनम्। अतः जीवभेदः तत्र तत्त्वरूपेण उद्भूतः अभूत्। जीवजडभेदस्य औचित्यम् अवश्यम् अवगन्तव्यम्। जडवस्तु नाम प्रकृतेः निर्मितं
पृथ्वी अप्पु तेजस्सु वायो आकाश इति पंचभूतात्मकं द्रव्यं तथा च तद्विकाराः अनेके इतरपदार्थाः जल वायु खनिज अश्व वृक्षः इत्यादि पदार्थाः नदी समुद्रादि पदार्थाः तत्र अवगण्यन्ते। अतः जीवस्य जडेन साकं स्नेहः नाम जडस्य संरक्षणं। जीवः नाम मानवः चेतनप्रवृत्तिः चैतन्यं वृक्षान् नदीः इतर अचैतन्य पदार्थान् न विनाशयतु, तत्र मालिन्यं न वर्धयेत् इत्येव तत्त्वं तत्र निहितं वर्तते। एन्वायरन्मेण्टल् पोल्यूशन् इति अधुना यत् कथ्यते तत् अवश्यं मा भवितव्यं न भवितव्यम् इत्येव भेदसिद्धान्तस्य स्नेहसिद्धान्तस्य तृतीयं रूपम्। अतः सनातनधर्मस्य प्रतिपादकेषु वेदोपनिषत्पुराणादिषु एवम् उपदिश्यते यत् नदी जले क्षीवनं मलमूत्रादिविसर्जनं मालिन्यविसर्जनं मा भूयादिति। यत् अधुना नदीशुद्ध्यर्थं यत् निषिध्यते तत् सनातनधर्मे पूर्वं प्रतिपादितमेव आसीत् जीवजडस्नेहरूपेण। अतः अधुना यत् वायोः मालिन्यम् आकाशस्य अवकाशस्य मालिन्यं यत् दृश्यते तत् मानवकृतम् एव, तथा मा भूत् इत्येव सनातनधर्मस्य उपदेशः भासते। एवं जीवजडस्य स्नेहः, जडजडस्नेहस्य औचित्यम् एवं वर्तते यत् जडपदार्थाः स्वस्वस्वभावरीत्या अन्यजडपदार्थेन स्थैर्येण तिष्ठेयुः। तत्र यथा जले अथवा दुग्धे परस्परमेलनेन उभौ पदार्थौ मिलित्वा एकः पदार्थः भवति। सुवर्णेन साकं पित्तलस्य ताम्रस्य वा मेलनं भवितुं शक्यते। एते जडपदार्थाः स्वाभाविकगुणैः परस्परं मेलनं कुर्वन्तु, न अन्यथा इत्येव जडजडपदार्थस्नेहः। एवमेव ईश्वरजडभेदः जीवभेदः तत्तत् स्नेहसापेक्षः अथवा तत् परस्परस्नेहः भेदसापेक्षः इति चिन्तयित्वा भेदः प्रतिपादितः इति अवगन्तव्यः। अन्यत् तावत् जीवेषु स्वाभाविकतया परस्परं भेदः वर्तते, उच्चनीचभावः वर्तते। एतत् स्वाभाविक अनुभवः एव। तादृश स्वाभाविक अनुभवं सर्वेपि समानरीत्या वर्तितव्याः इति
विरोधिनां मतं निराकृत्य समानत्वस्य विशिष्टार्थं प्रतिपादयन्ति श्रीमध्वाचार्याः। सर्वेषां समानत्वं नाम स्वभाव गुणवैशिष्ट्यं लक्ष्यीकृत्य एव समत्वं भवितुं शक्यते। यथा भगवद्गीतायां कथितं सर्वेपि समाः नाम तत्तत् योग्यता अधिकृत्य अनुसृत्य तत्र समानरीत्या तत्तत् योग्यताम् अनुसृत्य समानरीत्या वर्तितव्यम् इत्येव अर्थः। अतः तारतम्यं न अस्वाभाविकं, सर्वमपि समम् इति यदि कथ्यते तत्तत् गुणानुसारं व्यवहारः कर्तव्यः इति मध्वमतस्य वैशिष्ट्यम्। अतः मध्वमतस्य ये प्रमेयाः वर्तन्ते से मानवकल्याणस्य अभिवृद्धये वर्तन्ते। अन्यत् तावत् मध्वमते स्वकर्तव्यस्य स्वकर्मणः आचरणस्य कृते महत्ता दत्ता वर्तते। कुरुभुङ्क्ष च कर्म निजं नियतं हरिपादविनम्रधिया इति सततम् इति मध्वाचार्यैः 12 स्तोत्रे प्रतिपादितं सनातनधर्मस्य सारः एव वर्तते। तथा च समग्र भगवद्गीता स्वस्ववर्णाश्रमविहित कर्तव्यपरिपालनम् अधिकृत्य एव वर्तते। तस्मिन् विक्षिप्तकाले जनाः आत्मनः कर्तव्यान् विहाय अन्यकार्येषु विमग्नाः सन्तः आत्मानं जीवनं व्यर्थम् अनुपालयन्ति स्म। तथा मा भूत्। स्वस्वकर्तव्यं वर्णाश्रमधर्माः नाम केवलं ब्राह्मणक्षत्रियवैश्यशूद्राः इति न, अधुना सहस्रं वर्णाः वर्तन्ते। आश्रमाः अपि जीवनशैलीम् अधिकृत्य वर्तन्ते। जीवनपद्धतिः तादृश आश्रमाः अपि सहस्राधिक आश्रमाः वर्तन्ते। तादृशरीत्या समाजः वर्णाश्रमरूपेण विभिन्नः वर्तते। प्रत्येकं जनः स्वस्वविहितवर्णम् अधिकृत्य आश्रमम् अधिकृत्य विहितकर्तव्यं कुर्युः। यदि सर्वेपि आत्मनः कर्तव्यपरिपालने रताः भवेत् तदानीन्तनकाले परस्परस्नेहः, शान्तिः, समाधानम्, असूयद्वेषादि अवगुणानाम् अभावः वर्धेत इत्येव मध्वमतस्य सारः। एवम् उपरि निर्दिष्टरीत्या मध्वमतं तावत् नित्यजीवनस्य उपकारितकतया मानवकल्याणाभिवृद्ध्यर्थं वर्तते। न केवलं भेदकारी अद्वैतनिराकरणरूपः इति नैव अवगन्तव्यं, नैव प्रतिपादितव्यं। तदानीन्तनकाले एतादृशरीत्या मध्वाचार्याणाम् उपदेशः अत्यन्तं प्रभावकारी तथा च कल्याणकारी च आसीत् इति अनुभवसिद्धमेव प्रतिपाद्यते। अधुना तावत् अहं श्री विद्याश्रीतीर्थानां मया साकं यत् अनुभवः पूर्वाश्रमे आसीत् तत् अधिकृत्य कतिपयवाक्यानि प्रतिपादयितुम् उत्सहे। श्री विद्याश्रीतीर्थाः पूर्वाश्रमे श्री डी प्रह्लादाचार्याः इति प्रसिद्धयशसः आसन्। यथा प्रह्लादः शान्तस्वभावः, भगवती श्रद्धावान्, कष्टकाले अपि भगवतः स्मरणं विहाय
नमविधभक्त्या परमात्मने स्थिररूपेण भक्तिं कुर्वाणः धैर्येण आसीत्। तथैव अस्माकं डी प्रह्लादाचार्याः अपि शान्तस्वभावाः अत्यन्तसाधुतमरीत्या वर्तयन्तः दृष्टाः आसन्। तिरुपतिस्थ राष्ट्रीयसंस्कृतविश्वविद्यालये भगवत्कृपया गुरुकृपया श्रीगुरुराजकृपया मह्यं कुलाधिपतिस्थाने स्थातुं समयः अवकाशः अवसरः शुभावसरः लब्धः आसीत्। तत्र डॉक्टर मुरलीमनोहर जोशी महाभागाः तदानीन्तनकाले HRD मन्त्रिवर्याः आसन्। ते मां दिल्लीनगरे सुष्ठुरूपेण जानन्तः आसन्। मम संस्कृतनिष्ठाम् अवधारणाशक्तिं योजना सामर्थ्यं च दृष्ट्वा ते माम् एतद्विश्वविद्यालयस्य मानितविश्वविद्यालयस्य कुलाधिपतित्वेन नियोजितवन्तः। पूर्वं तावत् SV रघुनाथाचार्याः कुलपतयः आसन्। तदानीन्तनकाले एव अहं द्वैतवेदान्तविभागं स्थापितवान्। तेषां कार्यकालस्य समाप्त्यवसरे अन्यं कुलपतिं नियोजयितुम् अवकाशः आसीत्। तदा श्री पेजावरस्वामिनां साहाय्येन तेषां कृपया च मुरलीमनोहर जोशी महोदयान् प्रति अहम् आधिकारिकतया प्रतिपादितवान् यत् श्री डी प्रह्लादाचार्यः ये तदानीन्तनकाले बेङ्गळूरु विश्वविद्यालये प्राध्यापकाः आसन् तेषां नियोजनं भवतु इति मम सौभाग्येन एते अनुमोदयन् 5 वर्षाणि यावत् श्री तिरुपति राष्ट्रीयसंस्कृतविश्वविद्यालये ते कुलपतिस्थानम् अलङ्कृतवन्तः। मया कुलाधिपतिस्थाने स्थातुम् अवकाशः लब्धः इति अहं मम सौभाग्यम् इति मन्ये। तदानीन्तनकालः तत्रत्य प्राध्यापकाः अध्यापकाः सामान्यजनाः सर्वकारस्य अधिकारिणः अपि मानयन्ति यत् सः कार्यकालः दुग्धे मधु मिश्रीकृत्य दुग्धमधु भवति अथवा शर्करां मिश्रीकृत्य शर्करा दुग्धं भवति। तथा अत्यन्तं सफलभूतः कार्यकालः आसीत् इति अनेके जनाः अधुना अपि स्मरन्ति। तदानीन्तनकाले एव विश्वविद्यालयस्य NAAC द्वारा A+ ग्रेड् प्राप्तं। संस्कृत साइंस एग्जिबिशन इति नूतनयोजना आयोजिता। संस्कनेट इति कंप्यूटर्स उपयोगः संस्कृतप्रपञ्चे नियोजितः। अनेके नूतन कार्यक्रमाः उपक्रमाः प्रारब्धाः। श्री डी प्रह्लादाचार्यः अत्यन्तं कार्ये दक्षाः तथा च झटिति कार्यं कुर्वाणाः सर्वेषाम् आदरं प्राप्तवन्तः आसन्। एकम् अनुभवं कथयितुम् अभिलषामि। तत्र मुरलीमनोहर जोशी महोभागः
विश्वविद्यालयं प्रति आहूताः आसन्। दीक्षान्तसमारोहस्य मुख्यातिथिरूपेण अध्यक्षीयभाषणं प्रदातुं ते अस्माकं डी प्रह्लादाचार्यान् दृष्ट्वा एवम् उद्गारं कृतवन्तः, भवतां कुलपतिः अधिकतया न सम्भाषते एव, सदा कार्ये रतः एव दृश्यते इति। अहम् उपहासेन तत्र उत्तरितवान्, ते कार्यं कुर्वन्ति, भाषणं न कुर्वन्ति, परन्तु भाषणस्य सर्वान् अवकाशान् मह्यं दत्तवन्तः। अहं भाषणं करोमि, तेषां कार्यकरणप्रवृत्तिः मम उपकारी भवति इति अहम् उपहासेन कथितवान्। एतादृशरीत्या डी प्रह्लादाचार्याः तत्रत्य विद्यापीठस्थ अनेककोलाहलविषयान् दूरीकृत्य शान्तिं, परस्परसौहार्दम् अत्यन्तं विद्वत्तापूर्वकरीत्या तत्रत्य कार्याणि कृत्वा विद्यापीठस्य गुणवत्तां वर्धितवन्तः। तेषां कार्यकाले श्री आनन्दः इति वित्तीयकोशं दक्षरूपेण साधयन् आसीत्। तेषां सर्वेषां सौहार्दभावं परस्परदक्षरीत्या कार्यकरणं शैलीम् अधुनापि अहं कार्तज्ञपूर्वं स्मरामि। एतेषां कार्यकरणकौशलेन एव अस्माकं राष्ट्रीयसंस्कृतविश्वविद्यालयः NAAC द्वारा A+ ग्रेड् सम्पादितवान् इत्ययं प्रमोदावहो विषयः। डीम्ड यूनिवर्सिटी मानितविश्वविद्यालयः A+ ग्रेड् प्रापितवान् इति सर्वत्र उदन्तः प्रकटीकृतः मान्यताम् अवाप्तवान्। अहम् अत्यन्तम् इच्छामि स्म यत् एतेषां कुलपतित्वकार्यकालः इतोप्यधिकतया 5 वर्षं यावत् वर्धेत इति, परन्तु तदानीन्तनकाले राजकीयपरिवर्तनं सञ्जातम्। अनेन सप्ताहावसरे एव एतत् सञ्जातम् इति द्वितीयकालः न लब्धः इति हन्त। अहम् आवृत्तिद्वयं यावत् 10 वर्षाणि यावत् तत्र कुलाधिपतिस्थानम् अलङ्कृतवान् गुरूणाम् अनुग्रहेण। तदानीन्तनकाले एव व्यासरायमठस्य अधिपतित्वेन कार्यं कर्तुम् एतेभ्यः अवकाशः आसीत्। अहं बहुवारं कथयामि स्म यत् भवन्तः एव तत्र व्यासराजादिशाः भवन्तु इति, परन्तु भगवतः सङ्कल्पः। अधुना एते विद्याश्रीशाः इति अधुना अधिपतित्वं प्राप्तवन्तः। तथा च श्रीव्यासरायमठस्य कीर्तिं, गुणवत्तां, ज्ञानकार्ये रतिं बहु समर्थरीत्या प्रचालयन्ति इति सन्तोषम् अनुभवामः। तदानीन्तनकाले अहं
तिरुपति मन्दिरस्य बोर्ड इत्यस्यापि सदस्यः अभूवम्। तदानीन्तनकाले व्यासरायमठस्य गृहीतं क्षेत्रं पुनः व्यासरायमठाय प्रदापयितुं बहु कार्यं कृतवान्। व्यासरायमठस्य स्थानम् अधुना यत् वर्तते तिरुमलक्षेत्रे तदानीन्तनकाले यत्किञ्चित् मम प्रयत्नेन श्रीव्यासराजानुग्रहेण समभूत् इति सर्वे जनाः जानन्ति। एतां सेवां कर्तुमेव मां टीटीडी बोर्ड सदस्यत्वेन व्यासरायमठाधीशाः व्यासरायगुरवः मां स्थापितवन्तः इव भाति। अधुना कतिपयकालपूर्वं मह्यम् एतत् कार्यस्य संस्मरणार्थम् इव सम्माननं कृतवन्तः। व्यासरायस्य धुरन्धरः इति अनुग्रहं कृतवन्तः श्री श्री विद्याश्रीतीर्थाः। तेभ्यः अहं सप्रश्रयं प्रणामसहस्रान् विज्ञाप्य विरमामि। अस्मिन् लेखने भाषणे च यदि कानिचन स्खलितानि भवेयुः सदयहृदयाः सुजनाः क्षाम्यन्तु इति सम्प्रार्थ्य श्रीराघवेन्द्रस्वामिनां मठाधीशान् मम गुरवः इति निमित्तेन नमस्कृत्य श्री राघवेन्द्रस्वामिनां सविधे श्री व्यासराजस्तदवतारभूत पूर्वावतारभूतानां श्री व्यासरायस्वामिनां सविधे श्री तिरुपति वेंकटेश्वर सन्निधाने च समर्प्य विरमामि इति शम्।